श्री बगलामुखी स्तोत्रम। श्री गणेशाय नमः। प्रस्तुत स्तोत्र प्राचीन दुर्लभ ग्रंथ रुद्रियामल तंत्र से उद्धृत है। इस स्तोत्र का पाठ करने से मां बगला अत्यंत प्रसन्न होती है और प्राणियों के शत्रुओं का स्तंभन, आपदाओं का नाश और सौभाग्य का एक ऐसा उदय करती है कि शत्रु स्तंभित होकर उस प्राणी को देखते ही रह जाते हैं। विनियोग। ॐ अस्य श्री बगलामुखी स्तोत्रस्य नारद ऋषिः, श्री बगलामुखी देवता, त्रिष्टुप् छन्दः, मम सन्निहितानां विरोधीनां दुष्टानां वाङ्मुखपद बुद्धीनां स्तंभनार्थे श्री महामाया बगलामुखी वरप्रसाद सिद्ध्यर्थं जपे विनियोगः। अंगन्यास। ॐ ह्लीं अंगुष्ठाभ्यां नमः। अंगूठे का स्पर्श करें। ॐ बगलामुखी तर्जनीभ्यां स्वाहा। तर्जनी का स्पर्श करें। ॐ सर्वदुष्टानां मध्यमाभ्यां वषट्। मध्यमा का स्पर्श करें। ॐ वाचं मुखं पदं स्तंभय अनामिकाभ्यां हुं। अनामिका का स्पर्श करें। ॐ जिह्वां कीलय कनिष्ठिकाभ्यां वौषट्। कनिष्ठिका का स्पर्श करें। ॐ बुद्धि विनाशय लीं ॐ स्वाहा करतल कर पृष्ठाभ्यां फट्। हथेली के अगले व पृष्ठ भागों का स्पर्श यानी मिलाएं। हृदयादि न्यास। ॐ लीं हृदयाय नमः। हृदय का स्पर्श करें। ॐ बगलामुखी शिरसे स्वाहा। सिर का स्पर्श करें। ॐ सर्वदुष्टानां शिखायै वषट्। शिखा का स्पर्श करें। ॐ वाचं मुखं पदं स्तंभय कवचाय हुं। दोनों हाथों से कवच बनाएं। ॐ जिह्वां कीलय नेत्रत्रयायै वौषट्। दोनों नेत्रों का स्पर्श करें। ॐ बुद्धिं विनाशय ह्लीं ॐ स्वाहा अस्त्राय फट्। 3 चुटकी व ताली बजाएं। सर्वप्रथम विधि योग करें और हाथ में लिया हुआ जल भूमि पर छोड़ दें। तदोपरांत मंत्र का अंग न्यास करें। ध्यान। सौवर्णासन संस्थितां त्रिनयनां पितांशुकोल्लासिनीं हेमाभाङ्गरुचिं शशाङ्कमुकुटां सचम्पकसग्रयुतां हस्तैर्मुद्गरपाशवज्र रसनां संबिभ्रतिं भूषणैः व्याप्ताङ्गी बगलामुखीं त्रिजगतां संस्तंभिनी चिन्तयेत। जप मंत्र। ॐ ह्लीं बगलामुखी सर्वदुष्टानां वाचं मुखं पदं स्तंभय जिह्वां कीलय बुद्धिं विनाशय ह्लीं ॐ स्वाहा। स्तोत्र। मध्ये सुधाब्धिमणिमण्डपरत्नवेद्यां सिंहासनोपरि गतां परिपीतवर्णां पीताम्बराभरणमाल्यविभूषिताङ्गीं देवीं भजामि धृतमुद्गरवैरिजिह्वाम्। जिह्वाग्रमादाय करेण देवीं वामेन शत्रून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढयां द्विभुजां नमामि। अमृत सागर के मध्य मणिमंडप की रत्न वेदी पर एक सिंहासन पर पीत वर्णा देवी विराजमान है। उनके वस्त्राभूषण, माला, सब कुछ पीत रंग के हैं। बाएं हाथ में शत्रु की जिह्वा पकड़कर दाहिने हाथ में मुद्गर लेकर शत्रु पर प्रहार कर रही हैं। ऐसी मां पीतांबरा को मैं प्रणाम करता हूं। चलत्कनककुण्डलोल्लसित चारुगण्डस्थलां लसत्कनकचम्पकद्युति मदिन्दुमिम्बाननां गदाहत विपक्षकां कलित लोलजिह्वां चलां स्मरामि बगलामुखीं विमुख वाङ्मनः स्तम्भिनीम्। चंचल स्वर्ण कुंडलों से सुसज्जित कपोलों वाली, कनक व चंपा के पुष्प जैसे शरीर की कांति पूर्ण चंद्रमुखी, गदा प्रहार से शत्रुओं की हंता, सुंदर चंचल जिह्वा वाली, विमुखों की वाणी व मन का स्तंभन करने वाली मां बगलामुखी का मैं स्मरण करता हूं। पीयूषोदधि मध्यचारु विलसद् रत्नोज्ज्वले मण्डपे तत्सिंहासनमूलपतित रिपुं प्रेतासनाध्यासिनीं स्वर्णाभां करपीडितारी रसनां भ्राम्यद्गदां विभ्रमां यस्त्वां ध्यायति यान्ति तस्य विलयं सद्योत्सर्वापदः। जो साधक अमृत समुद्र के मध्य में रत्नोज्वलित मंडप, रत्न जड़ित सिंहासन पर आसीन, स्वर्ण आभा वाली, एक हाथ से शत्रु जिह्वा और दूसरे में घूमती हुई गदा धारण किए हुए, प्रेतासन पर आसीन, रिपुओं के शीश को झुकाने वाली आपका ध्यान करता है, उसकी सभी आपदाओं का तुरंत विलय हो जाता है, अर्थात नाश हो जाता है। देवी त्वच्चरणाम्बुजार्चन कृते यः पीतपुष्पाञ्जलिं मुद्रा वामकरे निधाय च मनन्मन्त्रों मनोज्ञाक्षरं पीताध्यानपरोत्कुम्भक वशाद् बीज स्मरेत् पार्थिवं तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवत् तत्क्षणात्। है देवी, जो साधक आपके चरण कमलों का पीत पुष्पों की अंजलि से अर्चन करता है, मुद्रा बनाकर आपके ध्यान में तत्पर होकर कुंभक मनोहर अक्षर वाले भूमि बीज लम का स्मरण करता है, उसके अमित्रों अर्थात शत्रुओं की वाणी और हृदय में तत्क्षण जड़ता आ जाती है, अर्थात स्तंभन हो जाता है। वादी मुकतिरङ्कति क्षितिपतिर्वैश्वानरः शीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी खर्वति सर्वविच्च जडति त्वधन्त्रणा श्रीनित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः। है कल्याणी, आपके मंत्र के द्वारा मंत्रित किया हुआ वादी गूंगा, छत्रपति रंक, अग्नि शीतल, क्रोधी शांत, दुर्जन सुजन, धावक लंगड़ा, गर्व युक्त छोटा और सर्वज्ञ जड़ हो जाता है। अतएव हे लक्ष्मी स्वरूपा नित्य मां बगला कल्याणी, मैं आपको प्रतिदिन नमन करता हूं। मन्त्रस्तावदलं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रवादी नियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते मातः श्रीबगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे त्वन्नाम स्मरेण संसदि मुखस्तम्भों भवेत् वादिनाम्। शत्रुओं के दल के दमन के लिए आपका मंत्र ही पर्याप्त है और वैसा ही पवित्र स्तोत्र भी। वक्ताओं के नियंत्रण हेतु आपका त्रिलोक प्रसिद्ध आपका विजयशाली यंत्र भी विलक्षण है। मां श्री बगला, आपका यह ललित नाम जिस भी साधक के मुख की शोभा बढ़ाता है, वो धन्य है, क्योंकि आपके नाम के स्मरण मात्र से ही वक्ताओं के मुख स्तंभित हो जाते हैं। दुष्टस्तम्भनमुग्रविघ्न शमनं दारिद्र्यविद्रावणं भूभृत्सनमनं च यन्मृग दृशां चेतः समाकर्षणं सौभाग्यैकनिकेतनं समदृशां कारुण्यपूर्णेक्षणे मृत्यो मारणमाविरस्तु पुरतो मात्स्तव्यं वपुः। दुष्टों का स्तंभन करने वाला, उग्र विघ्नों का शमन कारक, दरिद्रता का नाश करने वाला, भूपतियों का दमन कारक, मृग जैसी चंचल चितवनों वाली के चित्त का भी आकर्षण करने वाला, सौभाग्य का एकमात्र निवास, करुणापूर्ण नेत्रों वाला, मृत्यु का भी मारण करने वाला आपका सुंदर शरीर है मां, मुझे दर्शन दो। मातर्भञ्जय मद्विपक्ष वदनं जिह्वां च सङ्कीलय ब्राह्मीं यन्त्रेय दैत्यदेव गिषणामुग्रां गतिं स्तम्भय शत्रुञ्चूर्णय देवी तीक्ष्णगतया गौराङ्गी पीताम्बरे विघ्नोघं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे। हे गौरांगी पीताम्बरे, हे देवी, मेरे शत्रुओं की वाणी को बंद कर दो, उनकी जिह्वा को कील दो। ब्राह्मी मुद्रा धारण कर दैत्य और देवों की उग्र गति को स्तंभित कर दो। मां, अपनी तीक्ष्ण गदा से मेरे शत्रुओं को चूर्ण कर दो। अपनी करुणापूर्ण दृष्टि से साधकों के विघ्न समूह को दूर कर दो। मातर्भैरवी भद्रकाली विजये वाराहि विश्वाश्रये श्रीविद्ये समये महेशी बगले कामे शिवा मे रमे मातङ्गी त्रिपुरे परात्परतरे स्वर्गापवर्गप्रदे दासोऽहं शरणागतः करुणया विश्वेश्वरी त्राहि माम्। है मां भैरवी, भद्रकाली, विजया, वाराही, भुवनेश्वरी, श्री विद्या, षोडशी, महेशी, बगला, रमा अर्थात कमला, मातंगी, सब आप ही हैं। मां, स्वर्ग और मोक्ष प्रदायिनी भी आप ही हैं। हे मां, हे विश्वेश्वरी, करुणा करके मेरी रक्षा करो। मैं आपका दास हूं और आपकी शरण में हूं। त्वं विद्या परमा त्रिलोकजननी विघ्नोघविध्वंसिनी योषाकर्षणकारिणी त्रिजगतामानन्दसंवर्धिनी दुष्टोच्चाटनकारिणी पशुमनः सम्मोहसन्दायिनी जिह्वाकीलन भैरवी विजयते ब्रह्मास्त्रविद्या परा। आप परम विद्याएं, त्रिलोक जननी हैं। विघ्नों का नाश करने वाली, स्त्रियों को आकर्षित करने वाली है, तीनों जगतों का आनंद संवर्धन करने वाली हैं, दुष्टों का उच्चाटन करने वाली, पशु मन को सम्मोहन देने वाली, दुष्टों की जिह्वा कीलन में भैरवी है और विजय प्रदान करने में परा ब्रह्मास्त्र विद्या है। पीतवस्त्रवसनाभरी देह प्रेतजासन निवेशित देहां फुल्लपुष्परविलोचन रम्यां दैत्यजालदहनोज्ज्वल भूषां पर्यङ्कोपरि लसद्विभुजां कम्बु हेम्नत्कुण्डलोलां वैरि निर्दलकारणरोषां चिन्तयामि बगलां हृदयाब्जे। पीत वस्त्रा, शत्रु के शव पर आसन लगाए, पुष्प की तरह कोमलांगी, सूर्य की तरह नेत्रों वाली, दैत्यों के लिए उज्जवल वस्त्र धारण किए, पलंग पर शोभायमान, दो हाथों वाली, वलयाकार स्वर्ण कुंडल से शोभित, बैरियों के दलन हेतु अत्यंत रोषयुक्त मां बगला का मैं हृदय कमल में ध्यान करता हूं। यत्कृतं जप सन्ध्यानं चिन्तनं परमेश्वरी शत्रूणां स्तम्भनार्थाय तद्गृहाण नमोऽस्तु ते। हे पराम्बा, हे परमेश्वरी, हे बगले, दुष्टों के स्तंभनार्थ। आपके विषय में मैंने जपादि पूर्वक जो भी कहा है उसे आप स्वीकार करें। मां पीतांबरा, आपको मेरा बारंबार नमस्कार है। जय मां बगलामुखी। इस पवित्र यात्रा में हमारे साथ होने के लिए धन्यवाद। शक्ति के एहसास से को भीतर की शक्ति को जगाने दें। श्री वाराही, बगलामुखी एवं प्रत्यंगिरा अम्मा के बारे में ज्ञान प्राप्त करें, अभी सदस्यता लें और तंत्र और परिवर्तन के मार्ग पर चलते रहें। जय श्री अम्मा।